शुक्लां वरदं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रियः कुरूणामधिपस्य पालनीं प्रजासुवृत्तिं च मयुङ्क्तवेदितुं सवर्णिलिङ्गी विदितः समाजयौ युधिष्ठिरं द्वैतवने वने। द्विषां विघाताय विधातुमिच्छतो रहस्यनुज्ञामधिगम्य भूभृतः। द्विषां विघाताय विघातुमिच्छतो रहस्यनुज्ञामधिगम्य बुभृतः। द्विषां विघाताय विघातुमिच्छतो रहस्यनुज्ञामधिगम्य बुभृतः। ससौष्ठवौदार्यविशेषशालिनीं विनिश्चितार्थाम् इति वाचमाददे। ससौष्ठवादार्य ससौष्ठवौदार्य विशेषशालिनीं ससौष्ठवौदार्य विशेषशालिनीं विनिश्चितार्थामिति वाचमाददे। ससौष्ठवौदार्य विशेषशालिनीं विनिश्चितार्थामिति वाचमाददे। द्विषां विघाताय विघातुम् इच्छतः रहस् विधातुम् विधातुम् इच्छतः रहस् रहस्यनुज्ञां रहसि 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 अनुज्ञाम् अधिगम्य भूभृतः सः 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 औष सौष्ठवौदार्यविशेषशालिनीं सौष्ठवौदार्य विशेषशालिनीं विनिश्चितार्थाम् इति विनिश्चितार्थाम् इति वाचम् आददे। वाचम् आददे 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 किम् आददे वाचम् ताम् आददे वाचम् आददे। कः आददे सः आददे सः कथं भूतः भूभृतः कथं भवति भोः? भूभृतः षष्ठी सः कस्य आददे कस्य आददे भूभृतः आददे भूभृतः कथं भूतस्य भूभृतः इच्छतः किं कर्तुमिच्छतः किं कर्तुमिच्छतः विधातुम् इच्छतः तेषां किं कस्मै कस्मै विघाताय केषां केषां द्विषां किं कृत्वा सः आददे किं कृत्वा अधिगम्य रहस्यनुज्ञाम् अधिगम्य अनुज्ञाम् अधिगम्य रहसि अनुज्ञाम् अधिगम्य रहस्य किम् इति कीदृशीं वाचमाददे कीदृशीं वाचमाददे सौष्ठवौदार्य विशेषशालिनीं वाचमाददे कामिति विनिश्चितार्थाम् इति वाचमाददे। रहसि इति आदौ स्थापनीयम्। रहसि सः वनेचरः सः रहसि सः द्विषां विघाताय विधातुमिच्छतः भूभृतः अनुज्ञाम् अधिगम्य सौष्ठवौदार्य विशेषशालिनीं विनिश्चितार्थाम् इति वाचमाददे। वाचम् इति आददे आददे
अथवा முன்னூறு வாட்டி சொல்ல முடியும் அது சரியா रहसी सह रहसि सः विघात द्विषां विघाताय विधातुमिच्छतः भूभृतः अनुज्ञाम् अधिगम्य सौष्ठवौदार्यविशेषशालिनीं विनिश्चितार्थां वाचम् आददे इति वाचम् आददे इत्यपि वक्तुं शक्यते। रहसी सह द्विषां विघाताय विधातुम् इच्छतः भूभृतः अनुज्ञाम् अधिगम्य सौष्ठवौदार्य विशेषशालिनीं विनिश्चितार्थामिति विनिश्चितार्थां वाचमिति सः आददे। तत्र किमुच्यते इदानीं किम् पूर्वस्मिन् श्लोके किमुक्तम् इत्युक्तौ हितं मनो किं प्रियं मनोहारि हितैषिणः प्रियं मृषा प्रियं प्रवक्तुं न इच्छन्ति इति उक्तम्। तर्हि तस्य मनः न विव्यते, नाम इदानीं कठोरमपि सत्यं वक्तुं सः सिद्धः। So he was ready to tell even though the truth could have been is not so palatable. Okay, but he is addressing a king. Okay, so even then, if you know, we may feel that it is not appropriate to talk, harsh truths with the king, right? It's moreover like okay, you are speaking about a harsh truth, but in order to ensure that it is okay, you need to take a permission. So you see that in many movies kind of thing, if you may permit kind of thing. I wish to tell you the truth. तथा तर्हि रहसि नाम किम् एकान्ते so not along with everyone but in a very discreet place. सः नाम सः वनेचरः द्विषां विघाताय विधातुम् इच्छतः। द्विषां नाम शत्रूणां, विघाताय नाम तेषां नाशार्थं विधातुम् इच्छतः किमपि व्यापारं कर्तुम् इच्छतः। सो Yudhishthira was ready to do anything which will actually harm his enemies, right? Dvisham nama kim? Dvisham nama shatrunam. Vighatah nama kim? Vighatah nama nashah. Tesham nashaya kimapi kartum. Vidhatun nama kartum. Ichatah vanchataha tasya bhubhrutaha nama rajnyaha yudhishthirasya अनुज्ञाम अधिगम्य परमिशन। अनुज्ञा नाम किम? परमिशन। अनुज्ञाम नाम अनुमतिम अधिगम्य स्वीकृत्य, and he started speaking. So how was his word, how was his vak? सः सौष्ठव औदार्य विशेषशालिनीं विनिश्चितार्थाम् इति वाचम् आददे. So सौष्ठवम औदार्यम. So here सौष्ठवम means shabda sampatti. That means the words that which he was using was very, very good. And audaryam in the sense, here audaryam means with full of meaning. Right? So these both are the visheshas, the exceptional qualities that are there in the vak that he is using. That means the language that he was using was with full of good words and with good meaning. So it is not like he's speaking, there will be at times which the words may not seem to be very, grandeur in nature, or they carry that weight of that particular meaning kind of a thing. So he was using very good language. सौष्ठव औदार्य विशेषशाली नाम शब्द संपत्ति अर्थ संपत्ति रूपः यः विशेषः तादृश विशेष युक्तां वाचम् आददे. अनन्तरं सा वाक् कथमस्ति? विनिश्चितार्थ.
So if he was speaking, it was not making any ambiguity to the listener. It was only creating some vinishchita artha. So that means it was creating only meaning. I mean, it was very certain in nature. Vinishchita artham iti vachamadade. Iti means what? He started speaking like this. Iti vachamadade. So literally vachamadade means what? Taking. Something. Taking the vak. What do you mean by taking the vak? It is not like a ball. Take, right? So that means you start speaking. So iti vacha. In the coming shlokas, whatever he is saying, he started saying all that. द्विषाम् षकारान्त पुंलिंग द्विशब्दस्य षष्ठी विभक्ति बहुवचनान्तं रूपं विघाताय अकारान्त पुंलिंग विघात शब्दस्य चतुर्थी विभक्ति एकवचनान्तं रूपं विधातुं तुमुन् नन्तम् अव्ययम् तुमुनन्त अव्ययम् इच्छतः अकारान्त अकारान्तम् पच्यतः तकारान्त पुंलिंग इच्छत् शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं रहसि सकारान्त नपुंसकलिङ्ग सकारान्त नपुंसकलिङ्ग रहस् शब्दस्य सप्तमी विभक्ति एकवचनान्तं रूपम् अनुज्ञाम् आकारान्त स्त्रीलिंग अनुज्ञा शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपम् अधिगम्य लेबन्तम् अव्ययम् ल्यबन्ताभो भूभृतः तकारान्त पुंलिंग भूभृत् शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं सः दकारान्त पुंलिंग तत्शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं सौष्ठवौदार्य विशेषशालिनीम् ईकारान्त स्त्रीलिंग सौष्ठवौदार्य विशेषशालिनी शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं विनिश्चितार्थाम् आकारान्त स्त्रीलिंग विनिश्चितार्था शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपम् इति अव्ययपदं वाचं चकारान्त नपुंसकलिंग स्त्रीलिंग स्त्रीलिंग वाच शब्दस्य जी चकारान्त चकारान्त वाक् वाचौ वाचः चकारान्त चकारान्त स्त्रीलिंग वाच शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपम् आददे दा दाने इति धातोः आङ्गित्युपसर्गपूर्वकं दा दाने इति धातोः लिटि प्रथमपुरुष एकवचनं सौष्ठवौदार्य विशेषशालिनीम् सुष्ठु भावः सौष्ठवम् उदारस्य भावः औदार्यम् सौष्ठवञ्च औदार्यञ्च सौष्ठवौदार्ये सौष्ठवौदार्ये एव विशेषौ अथवा विशेषे सौष्ठवौदार्य विशेषे सौष्ठवौदार्य विशेषेण शीलते इति सौष्ठवौदार्य विशेषशालिनी तेन शालते शोभते सौष्ठवौदार्य विशेषेण शोभते इति शालते इति सौष्ठवौदार्य विशेषशालिनी विनिश्चितः अर्थः यस्याः सा विनिश्चितार्था विनिश्चितः अर्थः यस्याः सा विनिश्चितार्थः सा का वाक् तां विनिश्चितार्थाम् आर यू एबल टू नो अंडरस्टैंड व्हाट हाउ इट इज கொஞ்சம் கொஞ்சம் புரியுது இப்போ சௌஷ்டவௌதாரியம் அந்த ஃபர்ஸ்ட் சொன்ன அது சமாசம் என்ன சமாசம் that is not samasam actually அந்த சௌஷ்டவம் என்றது that is a tinganta kridant no what do you call என்ன சொல்றது that is one kind of a pratyaya vikarana pratyaya that happens so that is not actually samasa okay once recite this shloka
द्विषां विघाताय विघातुमिच्छतः रहस्यनुज्ञामधिगम्य भूभृतः ससौष्ठवौदार्यविशेषशालिनीं विनिश्चितार्थामिति वाचमाददे। ಹೋದ